ॐ श्री गणेशाय नमः। अथ श्री भास्कर स्तुतिः। त्वं भानो जगतश्चक्षुस्त्वमात्मा सर्वदेहिनां त्वं योनिः सर्वभूतानां त्वमाचारः क्रियावतां त्वं गतिः सर्वसाङ्ख्यानां योगिनां त्वं परायणाम् अनावृत्तार्गलद्वारं त्वं गतिस्त्वं मुमुक्षतां त्वया सन्धार्यते लोकस्त्वया लोकः प्रकाश्यते त्वया पवित्रीक्रियते निर्व्याजं पाल्यते त्वया त्वामुपस्थाय काले तु ब्रह्मणा वेदपारगाः स्वशाखा विहितैर्मन्त्रैः अर्चन्त्य ऋषिगणार्चितां तव दिव्यं रथं यान्ताम् अनुयान्ति वरार्थिनः सिद्धचारणगन्धर्वा यक्षगुह्यकपन्नगाः त्रयस्त्रिंशच्च वै देवास्तथा वैमानिका गणाः सोपेन्द्राः समहेन्द्राश्च त्वामिष्ट्वा सिद्धिमागताः उपयान्त्यर्चयित्वा तु त्वां वै प्राप्तमनोरथाः दिव्यमन्दारमालाभिस्तूर्णं विद्याधरोत्तमाः गुह्याः पितृगणाः सप्त ये दिव्या ये च मानुषाः ते पूजयित्वा त्वामेव गच्छन्त्यासु प्रधानतां वसवो मरुतो रुद्रा ये च साध्या मरीचिपाः वाल्खिल्यादयः सिद्धाः श्रेष्ठत्वं प्राणिनां गताः सब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते सन्ति चान्यानि सत्त्वानि वीर्यवन्ति महान्ति च न तु तेषां तथा दीप्तिः प्रभावो वा यथा तव ज्योतिंषि त्वयि सर्वाणि त्वं सर्वज्योतिषां पतिः त्वयि सत्यं च सत्त्वं च सर्वे भावाश्च सात्विकाः त्वत्तेजसा कृतं चक्रं सुनाभं विश्वकर्मणा देवारीणां मदो येन नासितः सारङ्गधन्वना त्वमादायान्शुभिस्तेजो निदाघे सर्वदेहिनां सर्वौषधीरसानां च पुनर्वर्षासु मुञ्चसि तपन्त्यन्ये दहन्त्यन्ये गर्जन्त्यन्ये तथा घनाः विद्योतन्ते प्रवर्षन्ति तव प्रावृषिरश्मयः न तथा सुखयत्यग्निर्न प्रावारा न कम्बलाः शीतवार्तादितं लोकं यथा तव मरीचयः त्रयोदशद्वीपवतीं गोभिर्भासयसे महीं त्रयाणामपि लोकानां हितायैकः प्रवर्तसे तव यद्युदयो न स्यात् अन्धं जगदिदं भवेत् न च धर्मार्थकामेषु प्रवर्तेरन्मनीषिणः आधानपशुबन्धेष्टि मन्त्रयज्ञतपः क्रियाः त्वत्प्रसादादवाप्यन्ते ब्रह्मक्षत्रविशां गणैः
यदहरब्रह्मणः प्रोक्तं सहस्रयुगसंहितां तस्य त्वमादिरन्तश्च कालज्ञैः परिकीर्तितः मनूनां मनुपुत्राणां जगतो मानवस्य च मन्वन्तराणां सर्वेषाम् ईश्वराणां त्वमीश्वरः संहारकाले सम्प्राप्ते तव क्रोधविनिःसृतः संवर्तकाग्निस्त्रैलोक्यं भस्मीकृत्यावतिष्ठते त्वदधीधिति समुत्पन्ना नानावर्णा महाघनाः सैरावताः शासनयः कुर्वन्त्याभूत्सम्प्लवम् कृत्वा द्वादशधात्मानं द्वादशादित्यतां गतः संहृत्यैकार्णवं सर्वं त्वं शोषयसि रश्मिभिः त्वामिन्द्रमाहुस्त्वं रुद्रस्त्वं विष्णुस्त्वं प्रजापतिः त्वमग्निस्त्वं मनः सूक्ष्मं प्रभुस्त्वं ब्रह्म शाश्वतं त्वं हंसः सविता भानुः अंशुमाली वृषा कपिः विवस्वान्मिहिरः पूषा मित्रो धर्मस्तथैव च सहस्ररश्मिरादित्यस्तपनस्त्वं गवां पतिः मार्तण्डोर्कोरविः सूर्यः शरण्यो दिनकृत्तथा दिवाकरः सप्तसप्तिर्धामकेशी विरोचनः आशुगामी तमोघ्नश्च हरिताश्वच्च कीर्त्यसे सप्तम्यामथवा षष्ठ्यां भक्त्या पूजां करोति यः अनिर्विण्णो नहङ्कारी तं लक्ष्मीर्भजते नरं न तेषामापदः सन्ति नाधयो व्याधयस्तथा ये तवानन्यमनसः कुर्वन्त्यर्चनवन्दनां सर्वरोगैर्विरहिताः सर्वपापविवर्जिताः त्वद्भावभक्त्याः सुखिनो भवन्ति चिरजीविनः त्वं ममापन्नकामस्य सर्वातिथ्यं चिकीर्षतः अन्नमन्नपते दातुम् अभितः श्रद्धयार्हसि ये च तेऽनुचराः सर्वे पादोपान्तं समाश्रिताः माठरारुणदण्डाद्यास्तांस्तान् वन्दे सनिक्षुभान् शुभया सहिता मैत्री याश्चान्या भूतमातरः ताश्च सर्वा नमस्यामि पातुं मां शरणागतां श्रीसूर्यदेवार्पणमस्तु त्वं भानो जगतश्चक्षुस्त्वमात्मा सर्वदेहिनां त्वं योनिः सर्वभूतानां त्वमाचारः क्रियावतां त्वं गतिः सर्वसाङ्ख्यानां योगिनां त्वं परायणाम् अनावृत्तार्गलद्वारं त्वं गतिस्त्वं मुमुक्षताम् त्वया सन्धार्यते लोकस्त्वया लोकः प्रकाश्यते त्वया पवित्रीक्रियते निर्व्याजं पाल्यते त्वया त्वामुपस्थाय काले तु ब्रह्मणा वेदपारगाः स्वशाखा विहितैर्मन्त्रैः अर्चन्त्य ऋषिगणार्चितां तव दिव्यं रथं यान्ताम् अनुयान्ति वरार्थिनः सिद्धचारण गन्धर्वा यक्षगुह्यकपन्नगाः
त्रयस्त्रिंशच्च वै देवास्तथा वैमानिका गणाः सोपेन्द्राः समहेन्द्राश्च त्वामिष्ट्वा सिद्धिमागताः उपयान्त्यर्चयित्वा तु त्वां वै प्राप्तमनोरथाः दिव्यमन्दारमालाभिस्तूर्णं विद्याधरोत्तमाः गुह्याः पितृगणाः सप्त ये दिव्या ये च मानुषाः ते पूजयित्वा त्वामेव गच्छन्त्यासु प्रधानताम् वसवो मरुतो रुद्रा ये च साध्या मरीचिपाः वाल्खिल्यादयः सिद्धाः श्रेष्ठत्वं प्राणिनां गताः सब्रह्मकेषु लोकेषु सप्तष्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते सन्ति चान्यानि सत्त्वानि वीर्यवन्ति महान्ति च न तु तेषां तथा दीप्तिः प्रभावो वा यथा तव ज्योतिंषि त्वयि सर्वाणि त्वं सर्वज्योतिषां पतिः त्वयि सत्यं च सत्त्वं च सर्वे भावाश्च सात्विकाः त्वत्तेजसा कृतं चक्रं सुनाभं विश्वकर्मणा देवारीणां मदो येन नासितः सारङ्गधन्वना त्वमादायान्शुभिस्तेजो निदाघे सर्वदेहिनां सर्वौषधीरसानां च पुनर्वर्षासु मुञ्चसि तपन्त्यन्ये दहन्त्यन्ये गर्जन्त्यन्ये तथा घनाः विद्योतन्ते प्रवर्षन्ति तव प्रावृषिरश्मयः न तथा सुखयत्यग्निर्न प्रावारा न कम्बलाः शीतवार्तादितं लोकं यथा तव मरीचयः त्रयोदशद्वीपवतीं गोभिर्भासयसे महीं त्रयाणामपि लोकानां हितायैकः प्रवर्तसे तव यद्युदयो न स्यात् अन्धं जगदिदं भवेत् न च धर्मार्थकामेषु प्रवर्तेरन्मनीषिणः आधानपशुबन्धेष्टि मन्त्रयज्ञतपः क्रियाः त्वत्प्रसादादवाप्यन्ते ब्रह्मक्षत्रविशां गणैः यदहरब्रह्मणः प्रोक्तं सहस्रयुगसंहितां तस्य त्वमादिरन्तश्च कालज्ञैः परिकीर्तितः मनूनां मनुपुत्राणां जगतो मानवस्य च मन्वन्तराणां सर्वेषाम् ईश्वराणां त्वमीश्वरः संहारकाले सम्प्राप्ते तव क्रोधविनिःसृतः संवर्तकाग्निस्त्रैलोक्यं भस्मीकृत्यावतिष्ठते त्वदधीधिति समुत्पन्ना नानावर्णा महाघनाः सैरावताः शासनयः कुर्वन्त्याभूत्सम्प्लवम् कृत्वा द्वादशधात्मानं द्वादशादित्यतां गतः संहृत्यैकार्णवं सर्वं त्वं शोषयसि रश्मिभिः त्वामिन्द्रमाहुस्त्वं रुद्रस्त्वं विष्णुस्त्वं प्रजापतिः त्वमग्निस्त्वं मनः सूक्ष्मं प्रभुस्त्वं ब्रह्म शाश्वतं
त्वं हंसः सविता भानुः अंशुमाली वृषा कपिः विवस्वान्मिहिरः पूषा मित्रो धर्मस्तथैव च सहस्ररश्मिरादित्यस्तपनस्त्वं गवां पतिः मार्तण्डोऽर्को रविः सूर्यः शरण्यो दिनकृत्तथा दिवाकरः सप्तसप्तिर्धामकेशी विरोचनः आशुगामी तमोघ्नश्च हरिताश्वच्च कीर्त्यसे सप्तम्यामथवा षष्ठ्यां भक्त्या पूजां करोति यः अनिर्विण्णो नहङ्कारी तं लक्ष्मीर्भजते नरं न तेषामापदः सन्ति नाधयो व्याधयस्तथा ये तवानन्यमनसः कुर्वन्त्यर्चनवन्दनां सर्वरोगैर्विरहिताः सर्वपापविवर्जिताः त्वद्भावभक्त्याः सुखिनो भवन्ति चिरजीविनः त्वं ममापन्नकामस्य सर्वातिथ्यं चिकीर्षतः अन्नमन्नपते दातुम् अभितः श्रद्धयार्हसि ये च तेऽनुचराः सर्वे पादोपान्तं समाश्रिताः माठरारुणदण्डाद्यास्तांस्तान् वन्दे सनिक्षुभान् शुभया सहिता मैत्री याश्चान्या भूतमातरः ताश्च सर्वा नमस्यामि पातुं मां शरणागताम् श्रीसूर्यदेवार्पणमस्तु त्वं भानो जगतश्चक्षुस्त्वमात्मा सर्वदेहिनां त्वं योनिः सर्वभूतानां त्वमाचारः क्रियावतां त्वं गतिः सर्वसाङ्ख्यानां योगिनां त्वं परायणाम् अनावृत्तार्गलद्वारं त्वं गतिस्त्वं मुमुक्षतां त्वया सन्धार्यते लोकस्त्वया लोकः प्रकाश्यते त्वया पवित्रीक्रियते निर्व्याजं पाल्यते त्वया त्वामुपस्थाय काले तु ब्रह्मणा वेदपारगाः स्वशाखा विहितैर्मन्त्रैः अर्चन्त्य ऋषिगणार्चितां तव दिव्यं रथं यान्ताम् अनुयान्ति वरार्थिनः सिद्धचारणगन्धर्वा यक्षगुह्यकपन्नगाः त्रयस्त्रिंशच्च वै देवास्तथा वैमानिका गणाः सोपेन्द्राः समहेन्द्राश्च त्वामिष्ट्वा सिद्धिमागताः उपयान्त्यर्चयित्वा तु त्वां वै प्राप्तमनोरथाः दिव्यमन्दारमालाभिस्तूर्णं विद्याधरोत्तमाः गुह्याः पितृगणाः सप्त ये दिव्या ये च मानुषाः ते पूजयित्वा त्वामेव गच्छन्त्यासु प्रधानताम् वसवो मरुतो रुद्रा ये च साध्या मरीचिपाः वाल्खिल्यादयः सिद्धाः श्रेष्ठत्वं प्राणिनां गताः सब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते सन्ति चान्यानि सत्त्वानि वीर्यवन्ति महान्ति च न तु तेषां तथा दीप्तिः
प्रभावो वा यथा तव ज्योतिंसि त्वयि सर्वाणि त्वं सर्वज्योतिषां पतिः त्वयि सत्यं च सत्वं च सर्वे भावाश्च सात्विकाः त्वत्तेजसा कृतं चक्रं सुनाभं विश्वकर्मणा देवारीणां मदो येन नासितः सारङ्गधन्वना त्वमादायान्सुभिस्तेजो निदाघे सर्वदेहिनां सर्वौषधीरसानां च पुनर्वर्षासु मुञ्चसि तपन्त्यन्ये दहन्त्यन्ये गर्जन्त्यन्ये तथा घनाः विद्योतन्ते प्रवर्षन्ति तव प्रावृषिरश्मयः न तथा सुखयत्यग्निर्न प्रावारा न कम्बलाः शीतवार्तादितं लोकं यथा तव मरीचयः त्रयोदशद्वीपवतीं गोभिर्भासयसे महीं त्रयाणामपि लोकानां हितायैकः प्रवर्तसे तव यद्युदयो न स्यात् अन्धं जगदिदं भवेत् न च धर्मार्थकामेषु प्रवर्तेरन्मनीषिणः आधानपशुबन्धेष्टि मन्त्रयज्ञतपः क्रियाः त्वत्प्रसादादवाप्यन्ते ब्रह्मक्षत्रविशां गणैः यदहरब्रह्मणः प्रोक्तं सहस्रयुगसंहितां तस्य त्वमादिरन्तश्च कालज्ञैः परिकीर्तितः मनूनां मनुपुत्राणां जगतो मानवस्य च मन्वन्तराणां सर्वेषाम् ईश्वराणां त्वमीश्वरः संहारकाले सम्प्राप्ते तव क्रोधविनिःसृतः संवर्तकाग्निस्त्रैलोक्यं भस्मीकृत्यावतिष्ठते त्वदधीधिति समुत्पन्ना नानावर्णा महाघनाः सैरावताः शासनयः कुर्वन्त्या भूत्सम्प्लवां कृत्वा द्वादशधात्मानं द्वादशादित्यतां गतः संहृत्यैकार्णवं सर्वं त्वं शोषयसि रश्मिभिः त्वामिन्द्रमाहुस्त्वं रुद्रस्त्वं विष्णुस्त्वं प्रजापतिः त्वमग्निस्त्वं मनः सूक्ष्मं प्रभुस्त्वं ब्रह्म शाश्वतां त्वं हंसः सविता भानुः अंशुमाली वृषा कपिः विवस्वान्मिहिरः पूषा मित्रो धर्मस्तथैव च सहस्ररश्मिरादित्यस्तपनस्त्वं गवां पतिः मार्तण्डोर्कोरविः सूर्यः शरण्यो दिनकृत्तथा दिवाकरः सप्तसप्तिर्धामकेशी विरोचनः आशुगामी तमोघ्नश्च हरिताश्वच्च कीर्त्यसे सप्तम्यामथवा षष्ठ्यां भक्त्या पूजां करोति यः अनिर्विण्णो नहङ्कारी तं लक्ष्मीर्भजते नरं न तेषामापदः सन्ति नाधयो व्याधयस्तथा ये तवानन्यमनसः कुर्वन्त्यर्चनवन्दनां सर्वरोगैर्विरहिताः सर्वपापविवर्जिताः त्वद्भावभक्त्याः सुखिनो भवन्ति चिरजीविनः
त्वं ममापन्नकामस्य सर्वातिथ्यं चिकीर्षतः अन्नमन्नपते दातुम् अभितः श्रद्धयार्हसि ये च तेऽनुचराः सर्वे पादोपान्तं समाश्रिताः माठरारुणदण्डाद्यास्तांस्तान् वन्दे सनिक्षुभान् शुभया सहिता मैत्री याश्चान्या भूतमातरः ताश्च सर्वा नमस्यामि पातुं मां शरणागताम् श्रीसूर्यदेवार्पणमस्तु त्वं भानो जगतश्चक्षुस्त्वमात्मा सर्वदेहिनां त्वं योनिः सर्वभूतानां त्वमाचारः क्रियावतां त्वं गतिः सर्वसाङ्ख्यानां योगिनां त्वं परायणाम् अनावृत्तार्गलद्वारं त्वं गतिस्त्वं मुमुक्षताम् त्वया सन्धार्यते लोकस्त्वया लोकः प्रकाश्यते त्वया पवित्रीक्रियते निर्व्याजं पाल्यते त्वया त्वामुपस्थाय काले तु ब्रह्मणा वेदपारगाः स्वशाखा विहितैर्मन्त्रैः अर्चन्त्य ऋषिगणार्चिताम् तव दिव्यं रथं यान्ताम् अनुयान्ति वरार्थिनः सिद्धचारण गन्धर्वा यक्षगुह्यकपन्नगाः त्रयस्त्रिंशच्च वै देवास्तथा वैमानिका गणाः सोपेन्द्राः समहेन्द्राश्च त्वामिष्ट्वा सिद्धिमागताः उपयान्त्यर्चयित्वा तु त्वां वै प्राप्तमनोरथाः दिव्यमन्दारमालाभिस्तूर्णं विद्याधरोत्तमाः गुह्याः पितृगणाः सप्त ये दिव्या ये च मानुषाः ते पूजयित्वा त्वामेव गच्छन्त्यासु प्रधानताम् वसवो मरुतो रुद्रा ये च साध्या मरीचिपाः वाल्खिल्यादयः सिद्धाः श्रेष्ठत्वं प्राणिनां गताः सब्रह्मकेषु लोकेषु सप्तष्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते सन्ति चान्यानि सत्त्वानि वीर्यवन्ति महान्ति च न तु तेषां तथा दीप्तिः प्रभावो वा यथा तव ज्योतिंषि त्वयि सर्वाणि त्वं सर्वज्योतिषां पतिः त्वयि सत्यं च सत्त्वं च सर्वे भावाश्च सात्विकाः त्वत्तेजसा कृतं चक्रं सुनाभं विश्वकर्मणा देवारीणां मदो येन नासितः सारङ्गधन्वना त्वमादायान्शुभिस्तेजो निदाघे सर्वदेहिनां सर्वौषधीरसानां च पुनर्वर्षासु मुञ्चसि तपन्त्यन्ये दहन्त्यन्ये गर्जन्त्यन्ये तथा घनाः विद्योतन्ते प्रवर्षन्ति तव प्रावृषिरश्मयः न तथा सुखयत्यग्निर्न प्रावारा न कम्बलाः शीतवार्तादितं लोकं यथा तव मरीचयः त्रयोदशद्वीपवतीं गोभिर्भासयसे महीं
त्रयाणामपि लोकानां हितायैकः प्रवर्तसे तव यद्युदयो न स्यात् अन्धं जगदिदं भवेत् न च धर्मार्थकामेषु प्रवर्तेरन्मनीषिणः आधानपशुबन्धेष्टि मन्त्रयज्ञतपः क्रियाः त्वत्प्रसादादवाप्यन्ते ब्रह्मक्षत्रविशां गणैः यदहरब्रह्मणः प्रोक्तां सहस्रयुगसंहितां तस्य त्वमादिरन्तश्च कालज्ञैः परिकीर्तितः मनूनां मनुपुत्राणां जगतो मानवस्य च मन्वन्तराणां सर्वेषाम् ईश्वराणां त्वमीश्वरः संहारकाले सम्प्राप्ते तव क्रोधविनिःसृतः संवर्तकाग्निस्त्रैलोक्यं भस्मीकृत्यावतिष्ठते त्वदधीधिति समुत्पन्ना नानावर्णा महाघनाः सैरावताः शासनयः कुर्वन्त्याभूत्सम्प्लवां कृत्वा द्वादशधात्मानं द्वादशादित्यतां गतः संहृत्यैकार्णवं सर्वं त्वं शोषयसि रश्मिभिः त्वामिन्द्रमाहुस्त्वं रुद्रस्त्वं विष्णुस्त्वं प्रजापतिः त्वमग्निस्त्वं मनः सूक्ष्मं प्रभुस्त्वं ब्रह्म शाश्वतं त्वं हंसः सविता भानुः अंशुमाली वृषा कपिः विवस्वान्मिहिरः पूषा मित्रो धर्मस्तथैव च सहस्ररश्मिरादित्यस्तपनस्त्वं गवां पतिः मार्तण्डोर्कोरविः सूर्यः शरण्यो दिनकृत्तथा दिवाकरः सप्तसप्तिर्धामकेशी विरोचनः आशुगामी तमोघ्नश्च हरिताश्वच्च कीर्त्यसे सप्तम्यामथवा षष्ठ्यां भक्त्या पूजां करोति यः अनिर्विण्णो नहङ्कारी तं लक्ष्मीर्भजते नरं न तेषामापदः सन्ति नाधयो व्याधयस्तथा ये तवानन्यमनसः कुर्वन्त्यर्चनवन्दनां सर्वरोगैर्विरहिताः सर्वपापविवर्जिताः त्वद्भावभक्त्याः सुखिनो भवन्ति चिरजीविनः त्वं ममापन्नकामस्य सर्वातिथ्यं चिकीर्षतः अन्नमन्नपते दातुम् अभितः श्रद्धयार्हसि ये च तेऽनुचराः सर्वे पादोपान्तं समाश्रिताः माठरारुणदण्डाद्यास्तांस्तान् वन्दे सनिक्षुभान् शुभया सहिता मैत्री याश्चान्या भूतमातरः ताश्च सर्वा नमस्यामि पातुं मां शरणागताम् श्रीसूर्यदेवार्पणमस्तु त्वं भानो जगतश्चक्षुस्त्वमात्मा सर्वदेहिनां त्वं योनिः सर्वभूतानां त्वमाचारः क्रियावतां त्वं गतिः सर्वसाङ्ख्यानां योगिनां त्वं परायणाम् अनावृत्तार्गलद्वारं त्वं गतिस्त्वं मुमुक्षतां त्वया सन्धार्यते लोकस्त्वया लोकः प्रकाश्यते
त्वया पवित्रीक्रियते निर्व्याजं पाल्यते त्वया त्वामुपस्थाय काले तु ब्रह्मणा वेदपारगाः स्वशाखाविहितैर्मन्त्रैः अर्चन्त्य ऋषिगणार्चिताम् तव दिव्यं रथं यान्ताम् अनुयान्ति वरार्थिनः सिद्धचारणगन्धर्वा यक्षगुह्यकपन्नगाः त्रयस्त्रिंशच्च वै देवास्तथा वैमानिका गणाः सोपेन्द्राः समहेन्द्राश्च त्वामिष्ट्वा सिद्धिमागताः उपयान्त्यर्चयित्वा तु त्वां वै प्राप्तमनोरथाः दिव्यमन्दारमालाभिस्तूर्णं विद्याधरोत्तमाः गुह्याः पितृगणाः सप्त ये दिव्या ये च मानुषाः ते पूजयित्वा त्वामेव गच्छन्त्यासु प्रधानताम् वसवो मरुतो रुद्रा ये च साध्या मरीचिपाः वाल्खिल्यादयः सिद्धाः श्रेष्ठत्वं प्राणिनां गताः सब्रह्मकेषु लोकेषु सप्तष्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते सन्ति चान्यानि सत्त्वानि वीर्यवन्ति महान्ति च न तु तेषां तथा दीप्तिः प्रभावो वा यथा तव ज्योतिंषि त्वयि सर्वाणि त्वं सर्वज्योतिषां पतिः त्वयि सत्यं च सत्त्वं च सर्वे भावाश्च सात्विकाः त्वत्तेजसा कृतं चक्रं सुनाभं विश्वकर्मणा देवारीणां मदो येन नासितः सारङ्गधन्वना त्वमादायान्शुभिस्तेजो निदाघे सर्वदेहिनां सर्वौषधीरसानां च पुनर्वर्षासु मुञ्चसि तपन्त्यन्ये दहन्त्यन्ये गर्जन्त्यन्ये तथा घनाः विद्योतन्ते प्रवर्षन्ति तव प्रावृषिरश्मयः न तथा सुखयत्यग्निर्न प्रावारा न कम्बलाः शीतवार्तादितं लोकं यथा तव मरीचयः त्रयोदशद्वीपवतीं गोभिर्भासयसे महीं त्रयाणामपि लोकानां हितायैकः प्रवर्तसे तव यद्युदयो न स्यात् अन्धं जगदिदं भवेत् न च धर्मार्थकामेषु प्रवर्तेरन्मनीषिणः आधानपशुबन्धेष्टि मन्त्रयज्ञतपः क्रियाः त्वत्प्रसादादवाप्यन्ते ब्रह्मक्षत्रविशां गणैः यदहरब्रह्मणः प्रोक्तं सहस्रयुगसंहितां तस्य त्वमादिरन्तश्च कालज्ञैः परिकीर्तितः मनूनां मनुपुत्राणां जगतो मानवस्य च मन्वन्तराणां सर्वेषाम् ईश्वराणां त्वमीश्वरः संहारकाले सम्प्राप्ते तव क्रोधविनिःसृतः संवर्तकाग्निस्त्रैलोक्यं भस्मीकृत्यावतिष्ठते त्वदधीधिति समुत्पन्ना नानावर्णा महाघनाः
सैरावताः शासनयः कुर्वन्त्याभूत्सम्प्लवां कृत्वा द्वादशधात्मानं द्वादशादित्यतां गतः संहृत्यैकार्णवं सर्वं त्वं शोषयसि रश्मिभिः त्वामिन्द्रमाहुस्त्वं रुद्रस्त्वं विष्णुस्त्वं प्रजापतिः त्वमग्निस्त्वं मनः सूक्ष्मं प्रभुस्त्वं ब्रह्म शाश्वतं त्वं हंसः सविता भानुः अंशुमाली वृषा कपिः विवस्वान्मिहिरः पूषा मित्रो धर्मस्तथैव च सहस्ररश्मिरादित्यस्तपनस्त्वं गवां पतिः मार्तण्डोर्कोरविः सूर्यः शरण्यो दिनकृत्तथा दिवाकरः सप्तसप्तिर्धामकेशी विरोचनः आशुगामी तमोघ्नश्च हरिताश्वच्च कीर्त्यसे सप्तम्यामथवा षष्ठ्यां भक्त्या पूजां करोति यः अनिर्विण्णो नहङ्कारी तं लक्ष्मीर्भजते नरं न तेषामापदः सन्ति नाधयो व्याधयस्तथा ये तवानन्यमनसः कुर्वन्त्यर्चनवन्दनां सर्वरोगैर्विरहिताः सर्वपापविवर्जिताः त्वद्भावभक्त्याः सुखिनो भवन्ति चिरजीविनः त्वं ममापन्नकामस्य सर्वातिथ्यं चिकीर्षतः अन्नमन्नपते दातुम् अभितः श्रद्धयार्हसि ये च तेऽनुचराः सर्वे पादोपान्तं समाश्रिताः माठरारुणदण्डाद्यास्तांस्तान् वन्दे सनिक्षुभान् शुभया सहिता मैत्री याश्चान्या भूतमातरः ताश्च सर्वा नमस्यामि पातुं मां शरणागताम् श्रीसूर्यदेवार्पणमस्तु त्वं भानो जगतश्चक्षुस्त्वमात्मा सर्वदेहिनां त्वं योनिः सर्वभूतानां त्वमाचारः क्रियावतां त्वं गतिः सर्वसाङ्ख्यानां योगिनां त्वं परायणाम् अनावृत्तार्गलद्वारं त्वं गतिस्त्वं मुमुक्षताम् त्वया सन्धार्यते लोकस्त्वया लोकः प्रकाश्यते त्वया पवित्रीक्रियते निर्व्याजं पाल्यते त्वया त्वामुपस्थाय काले तु ब्रह्मणा वेदपारगाः स्वशाखा विहितैर्मन्त्रैः अर्चन्त्य ऋषिगणार्चितां तव दिव्यं रथं यान्ताम् अनुयान्ति वरार्थिनः सिद्धचारणगन्धर्वा यक्षगुह्यकपन्नगाः त्रयस्त्रिंशच्च वै देवास्तथा वैमानिका गणाः सोपेन्द्राः समहेन्द्राश्च त्वामिष्ट्वा सिद्धिमागताः उपयान्त्यर्चयित्वा तु त्वां वै प्राप्तमनोरथाः दिव्यमन्दारमालाभिस्तूर्णं विद्याधरोत्तमाः गुह्याः पितृगणाः सप्त ये दिव्या ये च मानुषाः ते पूजयित्वा त्वामेव गच्छन्त्यासु प्रधानतां वसवो मरुतो रुद्रा
ये च साध्या मरीचिपाः वाल्खिल्यादयः सिद्धाः श्रेष्ठत्वं प्राणिनां गताः सब्रह्मकेषु लोकेषु सप्तष्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते सन्ति चान्यानि सत्त्वानि वीर्यवन्ति महान्ति च न तु तेषां तथा दीप्तिः प्रभावो वा यथा तव ज्योतिंषि त्वयि सर्वाणि त्वं सर्वज्योतिषां पतिः त्वयि सत्यं च सत्त्वं च सर्वे भावाश्च सात्विकाः त्वत्तेजसा कृतं चक्रं सुनाभं विश्वकर्मणा देवारीणां मदो येन नासितः सारङ्गधन्वना त्वमादायांशुभिस्तेजो निदाघे सर्वदेहिनां सर्वौषधीरसानां च पुनर्वर्षासु मुञ्चसि तपन्त्यन्ये दहन्त्यन्ये गर्जन्त्यन्ये तथा घनाः विद्योतन्ते प्रवर्षन्ति तव प्रावृषिरश्मयः न तथा सुखयत्यग्निर्न प्रावारा न कम्बलाः शीतवार्तादितं लोकं यथा तव मरीचयः त्रयोदशद्वीपवतीं गोभिर्भासयसे महीं त्रयाणामपि लोकानां हितायैकः प्रवर्तसे तव यद्युदयो न स्यात् अन्धं जगदिदं भवेत् न च धर्मार्थकामेषु प्रवर्तेरन्मनीषिणः आधानपशुबन्धेष्टि मन्त्रयज्ञतपः क्रियाः त्वत्प्रसादादवाप्यन्ते ब्रह्मक्षत्रविशां गणैः यदहरब्रह्मणः प्रोक्तं सहस्रयुगसंहितां तस्य त्वमादिरन्तश्च कालज्ञैः परिकीर्तितः मनूनां मनुपुत्राणां जगतो मानवस्य च मन्वन्तराणां सर्वेषाम् ईश्वराणां त्वमीश्वरः संहारकाले सम्प्राप्ते तव क्रोधविनिःसृतः संवर्तकाग्निस्त्रैलोक्यं भस्मीकृत्यावतिष्ठते त्वदधीधिति समुत्पन्ना नानावर्णा महाघनाः सैरावताः शासनयः कुर्वन्त्याभूत्सम्प्लवम् कृत्वा द्वादशधात्मानं द्वादशादित्यतां गतः संहृत्यैकार्णवं सर्वं त्वं शोषयसि रश्मिभिः त्वामिन्द्रमाहुस्त्वं रुद्रस्त्वं विष्णुस्त्वं प्रजापतिः त्वमग्निस्त्वं मनः सूक्ष्मं प्रभुस्त्वं ब्रह्म शाश्वतं त्वं हंसः सविता भानुः अंशुमाली वृषा कपिः विवस्वान्मिहिरः पूषा मित्रो धर्मस्तथैव च सहस्ररश्मिरादित्यस्तपनस्त्वं गवां पतिः मार्तण्डोर्कोरविः सूर्यः शरण्यो दिनकृत्तथा दिवाकरः सप्तसप्तिर्धामकेशी विरोचनः आशुगामी तमोघ्नश्च हरिताश्वच्च कीर्त्यसे सप्तम्यामथवा षष्ठ्यां
भक्त्या पूजां करोति यः अनिर्विण्णो नहङ्कारी तं लक्ष्मीर्भजते नरं न तेषामापदः सन्ति नाधयो व्याधयस्तथा ये तवानन्यमनसः कुर्वन्त्यर्चनवन्दनां सर्वरोगैर्विरहिताः सर्वपापविवर्जिताः त्वद्भावभक्त्याः सुखिनो भवन्ति चिरजीविनः त्वं ममापन्नकामस्य सर्वातिथ्यं चिकीर्षतः अन्नमन्नपते दातुम् अभितः श्रद्धयार्हसि ये च तेऽनुचराः सर्वे पादोपान्तं समाश्रिताः माठरारुणदण्डाद्यास्तांस्तान् वन्दे सनिक्षुभान् शुभया सहिता मैत्री याश्चान्या भूतमातरः ताश्च सर्वा नमस्यामि पातुं मां शरणागताम् श्रीसूर्यदेवार्पणमस्तु त्वं भानो जगतश्चक्षुस्त्वमात्मा सर्वदेहिनां त्वं योनिः सर्वभूतानां त्वमाचारः क्रियावतां त्वं गतिः सर्वसाङ्ख्यानां योगिनां त्वं परायणाम् अनावृत्तार्गलद्वारं त्वं गतिस्त्वं मुमुक्षताम् त्वया सन्धार्यते लोकस्त्वया लोकः प्रकाश्यते त्वया पवित्रीक्रियते निर्व्याजं पाल्यते त्वया त्वामुपस्थाय काले तु ब्रह्मणा वेदपारगाः स्वशाखाविहितैर्मन्त्रैः अर्चन्त्य ऋषिगणार्चिताम् तव दिव्यं रथं यान्तम् अनुयान्ति वरार्थिनः सिद्धचारणगन्धर्वा यक्षगुह्यकपन्नगाः त्रयस्त्रिंशच्च वै देवास्तथा वैमानिका गणाः सोपेन्द्राः समहेन्द्राश्च त्वामिष्ट्वा सिद्धिमागताः उपयान्त्यर्चयित्वा तु त्वां वै प्राप्तमनोरथाः दिव्यमन्दारमालाभिस्तूर्णं विद्याधरोत्तमाः गुह्याः पितृगणाः सप्त ये दिव्या ये च मानुषाः ते पूजयित्वा त्वामेव गच्छन्त्यासु प्रधानताम् वसवो मरुतो रुद्रा ये च साध्या मरीचिपाः वाल्खिल्यादयः सिद्धाः श्रेष्ठत्वं प्राणिनां गताः सब्रह्मकेषु लोकेषु सप्तष्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते सन्ति चान्यानि सत्त्वानि वीर्यवन्ति महान्ति च न तु तेषां तथा दीप्तिः प्रभावो वा यथा तव ज्योतिंषि त्वयि सर्वाणि त्वं सर्वज्योतिसम्पतिः त्वयि सत्यं च सत्त्वं च सर्वे भावाश्च सात्विकाः त्वत्तेजसा कृतं चक्रं सुनाभं विश्वकर्मणा देवारीणां मदो येन नासितः सारङ्गधन्वना त्वमादायान्शुभिस्तेजो निदाघे सर्वदेहिनां सर्वौषधीरसानां च
पुनर्वर्षासु मुञ्चसि तपन्त्यन्ये दहन्त्यन्ये गर्जन्त्यन्ये तथा घनाः विद्योतन्ते प्रवर्षन्ति तव प्रावृषिरश्मयः न तथा सुखयत्यग्निर्न प्रावारा न कम्बलाः शीतवार्तादितं लोकं यथा तव मरीचयः त्रयोदश द्वीपवतीं गोभिर्भासयसे महीं त्रयाणामपि लोकानां हितायैकः प्रवर्तसे तव यद्युदयो न स्यात् अन्धं जगदिदं भवेत् न च धर्मार्थकामेषु प्रवर्तेरन्मनीषिणः आधानपशुबन्धेष्टि मन्त्रयज्ञतपः क्रियाः त्वत्प्रसादादवाप्यन्ते ब्रह्मक्षत्रविशां गणैः यदहरब्रह्मणः प्रोक्तं सहस्रयुगसंहितां तस्य त्वमादिरन्तश्च कालज्ञैः परिकीर्तितः मनूनां मनुपुत्राणां जगतो मानवस्य च मन्वन्तराणां सर्वेषाम् ईश्वराणां त्वमीश्वरः संहारकाले सम्प्राप्ते तव क्रोधविनिःसृतः संवर्तकाग्निस्त्रैलोक्यं भस्मीकृत्यावतिष्ठते त्वदधीधिति समुत्पन्ना नानावर्णा महाघनाः सैरावताः शासनयः कुर्वन्त्याभूत्सम्प्लवां कृत्वा द्वादशधात्मानं द्वादशादित्यतां गतः संहृत्यैकार्णवं सर्वं त्वं शोषयसि रश्मिभिः त्वामिन्द्रमाहुस्त्वं रुद्रस्त्वं विष्णुस्त्वं प्रजापतिः त्वमग्निस्त्वं मनः सूक्ष्मं प्रभुस्त्वं ब्रह्म शाश्वतं त्वं हंसः सविता भानुः अंशुमाली वृषा कपिः विवस्वान्मिहिरः पूषा मित्रो धर्मस्तथैव च सहस्ररश्मिरादित्यस्तपनस्त्वं गवां पतिः मार्तण्डोर्कोरविः सूर्यः शरण्यो दिनकृत्तथा दिवाकरः सप्तसप्तिर्धामकेशी विरोचनः आशुगामी तमोघ्नश्च हरिताश्वच्च कीर्त्यसे सप्तम्यामथवा षष्ठ्यां भक्त्या पूजां करोति यः अनिर्विण्णो नहङ्कारी तं लक्ष्मीर्भजते नरं न तेषामापदः सन्ति नाधयो व्याधयस्तथा ये तवानन्यमनसः कुर्वन्त्यर्चनवन्दनां सर्वरोगैर्विरहिताः सर्वपापविवर्जिताः त्वदभावभक्त्याः सुखिनो भवन्ति चिरजीविनः त्वं ममापन्नकामस्य सर्वातिथ्यं चिकीर्षतः अन्नमन्नपते दातुम् अभितः श्रद्धयार्हसि ये च तेऽनुचराः सर्वे पादोपान्तं समाश्रिताः माठरारुणदण्डाद्यास्तांस्तान् वन्देश निक्षुभान् शुभया सहिता मैत्री याश्चान्या भूतमातरः ताश्च सर्वा नमस्यामि पातुं मां शरणागताम्
श्रीसूर्यदेवार्पणमस्तु। त्वं भानो जगतश्चक्षुस्त्वमात्मा सर्वदेहिनां त्वं योनिः सर्वभूतानां त्वमाचारः क्रियावतां त्वं गतिः सर्वसाङ्ख्यानां योगिनां त्वं परायणाम् अनावृत्तार्गलद्वारं त्वं गतिस्त्वं मुमुक्षतां त्वया सन्धार्यते लोकस्त्वया लोकः प्रकाश्यते त्वया पवित्रीक्रियते निर्व्याजं पाल्यते त्वया त्वामुपस्थाय काले तु ब्रह्मणा वेदपारगाः स्वशाखा विहितैर्मन्त्रैः अर्चन्त्य ऋषिगणार्चितां तव दिव्यं रथं यान्ताम् अनुयान्ति वरार्थिनः सिद्धचारणगन्धर्वा यक्षगुह्यकपन्नगाः त्रयस्त्रिंशच्च वै देवास्तथा वैमानिका गणाः सोपेन्द्राः समहेन्द्राश्च त्वामिष्ट्वा सिद्धिमागताः उपयान्त्यर्चयित्वा तु त्वां वै प्राप्तमनोरथाः दिव्यमन्दारमालाभिस्तूर्णं विद्याधरोत्तमाः गुह्याः पितृगणाः सप्त ये दिव्या ये च मानुषाः ते पूजयित्वा त्वामेव गच्छन्त्यासु प्रधानताम् वसवो मरुतो रुद्रा ये च साध्या मरीचिपाः वाल्खिल्यादयः सिद्धाः श्रेष्ठत्वं प्राणिनां गताः सब्रह्मकेषु लोकेषु सप्तस्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते सन्ति चान्यानि सत्त्वानि वीर्यवन्ति महान्ति च न तु तेषां तथा दीप्तिः प्रभावो वा यथा तव ज्योतिंषि त्वयि सर्वाणि त्वं सर्वज्योतिषां पतिः त्वयि सत्यं च सत्त्वं च सर्वे भावाश्च सात्विकाः त्वत्तेजसा कृतं चक्रं सुनाभं विश्वकर्मणा देवारीणां मदो येन नासितः सारङ्गधन्वना त्वमादायान्शुभिस्तेजो निदाघे सर्वदेहिनां सर्वौषधीरसानां च पुनर्वर्षासु मुञ्चसि तपन्त्यन्ये दहन्त्यन्ये गर्जन्त्यन्ये तथा घनाः विद्योतन्ते प्रवर्षन्ति तव प्रावृषिरश्मयः न तथा सुखयत्यग्निर्न प्रावारा न कम्बलाः शीतवार्तादितं लोकं यथा तव मरीचयः त्रयोदशद्वीपवतीं गोभिर्भासयसे महीं त्रयाणामपि लोकानां हितायैकः प्रवर्तसे तव यद्युदयो न स्यात् अन्धं जगदिदं भवेत् न च धर्मार्थकामेषु प्रवर्तेरन्मनीषिणः आधानपशुबन्धेष्टि मन्त्रयज्ञतपः क्रियाः त्वत्प्रसादादवाप्यन्ते ब्रह्मक्षत्रविशां गणैः यदहरब्रह्मणः प्रोक्तं सहस्रयुगसंहितां
तस्य त्वमादिरन्तश्च कालज्ञैः परिकीर्तितः मनूनां मनुपुत्राणां जगतो मानवस्य च मन्वन्तराणां सर्वेषाम् ईश्वराणां त्वमीश्वरः संहारकाले सम्प्राप्ते तव क्रोधविनिःसृतः संवर्तकाग्निस्त्रैलोक्यं भस्मीकृत्यावतिष्ठते त्वदधीधिति समुत्पन्ना नानावर्णा महाघनाः सैरावताः शासनयः कुर्वन्त्या भूत्सम्प्लवां कृत्वा द्वादशधात्मानं द्वादशादित्यतां गतः संहृत्यैकार्णवं सर्वं त्वं शोषयसि रश्मिभिः त्वामिन्द्रमाहुस्त्वं रुद्रस्त्वं विष्णुस्त्वं प्रजापतिः त्वमग्निस्त्वं मनः सूक्ष्मं प्रभुस्त्वं ब्रह्म शाश्वतं त्वं हंसः सविता भानुः अंशुमाली वृषा कपिः विवस्वान्मिहिरः पूषा मित्रो धर्मस्तथैव च सहस्ररश्मिरादित्यस्तपनस्त्वं गवां पतिः मार्तण्डोऽर्को रविः सूर्यः शरण्यो दिनकृत्तथा दिवाकरः सप्तसप्तिर्धामकेशी विरोचनः आशुगामी तमोघ्नश्च हरिताश्वच्च कीर्त्यसे सप्तम्यामथवा षष्ठ्यां भक्त्या पूजां करोति यः अनिर्विण्णो नहङ्कारी तं लक्ष्मीर्भजते नरं न तेषामापदः सन्ति नाधयो व्याधयस्तथा ये तवानन्यमनसः कुर्वन्त्यर्चनवन्दनां सर्वरोगैर्विरहिताः सर्वपापविवर्जिताः त्वद्भावभक्त्याः सुखिनो भवन्ति चिरजीविनः त्वं ममापन्नकामस्य सर्वातिथ्यं चिकीर्षतः अन्नमन्नपते दातुम् अभितः श्रद्धयार्हसि ये च तेऽनुचराः सर्वे पादोपान्तं समाश्रिताः माठरारुणदण्डाद्यास्तांस्तान् वन्दे सनिक्षुभान् शुभया सहिता मैत्री याश्चान्या भूतमातरः ताश्च सर्वा नमस्यामि पातुं मां शरणागतां श्रीसूर्यदेवार्पणमस्तु त्वं भानो जगतश्चक्षुस्त्वमात्मा सर्वदेहिनां त्वं योनिः सर्वभूतानां त्वमाचारः क्रियावतां त्वं गतिः सर्वसाङ्ख्यानां योगिनां त्वं परायणाम् अनावृत्तार्गलद्वारं त्वं गतिस्त्वं मुमुक्षतां त्वया सन्धार्यते लोकस्त्वया लोकः प्रकाश्यते त्वया पवित्रीक्रियते निर्व्याजं पाल्यते त्वया त्वामुपस्थाय काले तु ब्रह्मणा वेदपारगाः स्वशाखाविहितैर्मन्त्रैः अर्चन्त्य ऋषिगणार्चितां तव दिव्यं रथं यान्ताम् अनुयान्ति वरार्थिनः सिद्धचारणगन्धर्वा यक्षगुह्यकपन्नगाः त्रयस्त्रिंशच्च वै देवास्
तथा वैमानिका गणाः सोपेन्द्राः समहेन्द्राश्च त्वामिष्ट्वा सिद्धिमागताः उपयान्त्यर्चयित्वा तु त्वां वै प्राप्तमनोरथाः दिव्यमन्दारमालाभिस्तूर्णं विद्याधरोत्तमाः गुह्याः पितृगणाः सप्त ये दिव्या ये च मानुषाः ते पूजयित्वा त्वामेव गच्छन्त्यासु प्रधानताम् वसवो मरुतो रुद्रा ये च साध्या मरीचिपाः वाल्खिल्यादयः सिद्धाः श्रेष्ठत्वं प्राणिनां गताः सब्रह्मकेषु लोकेषु सप्तष्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते सन्ति चान्यानि सत्त्वानि वीर्यवन्ति महान्ति च न तु तेषां तथा दीप्तिः प्रभावो वा यथा तव ज्योतिंषि त्वयि सर्वाणि त्वं सर्वज्योतिषां पतिः त्वयि सत्यं च सत्त्वं च सर्वे भावाश्च सात्विकाः त्वत्तेजसा कृतं चक्रं सुनाभं विश्वकर्मणा देवारीणां मदो येन नासितः सारङ्गधन्वना त्वमादायान्शुभिस्तेजो निदाघे सर्वदेहिनां सर्वौषधीरसानां च पुनर्वर्षासु मुञ्चसि तपन्त्यन्ये दहन्त्यन्ये गर्जन्त्यन्ये तथा घनाः विद्योतन्ते प्रवर्षन्ति तव प्रावृषिरश्मयः न तथा सुखयत्यग्निर्न प्रावारा न कम्बलाः शीतवार्तादितं लोकं यथा तव मरीचयः त्रयोदशद्वीपवतीं गोभिर्भासयसे महीं त्रयाणामपि लोकानां हितायैकः प्रवर्तसे तव यद्युदयो न स्यात् अन्धं जगदिदं भवेत् न च धर्मार्थकामेषु प्रवर्तेरन्मनीषिणः आधानपशुबन्धेष्टि मन्त्रयज्ञतपः क्रियाः त्वत्प्रसादादवाप्यन्ते ब्रह्मक्षत्रविशां गणैः यदहरब्रह्मणः प्रोक्तं सहस्रयुगसंहितां तस्य त्वमादिरन्तश्च कालज्ञैः परिकीर्तितः मनूनां मनुपुत्राणां जगतो मानवस्य च मन्वन्तराणां सर्वेषाम् ईश्वराणां त्वमीश्वरः संहारकाले सम्प्राप्ते तव क्रोधविनिःसृतः संवर्तकाग्निस्त्रैलोक्यं भस्मीकृत्यावतिष्ठते त्वदधीधिति समुत्पन्ना नानावर्णा महाघनाः सैरावताः शासनयः कुर्वन्त्याभूत्सम्प्लवां कृत्वा द्वादशधात्मानं द्वादशादित्यतां गतः संहृत्यैकार्णवं सर्वं त्वं शोषयसि रश्मिभिः त्वामिन्द्रमाहुस्त्वं रुद्रस्त्वं विष्णुस्त्वं प्रजापतिः त्वमग्निस्त्वं मनः सूक्ष्मं प्रभुस्त्वं ब्रह्म शाश्वतं त्वं हंसः सविता भानुः
अंशुमाली वृषा कपिः विवस्वान्मिहिरः पूषा मित्रो धर्मस्तथैव च सहस्ररश्मिरादित्यस्तपनस्त्वं गवां पतिः मार्तण्डोर्कोरविः सूर्यः शरण्यो दिनकृत्तथा दिवाकरः सप्तसप्तिर्धामकेशी विरोचनः आशुगामी तमोघ्नश्च हरिताश्वच्च कीर्त्यसे सप्तम्यामथवा षष्ठ्यां भक्त्या पूजां करोति यः अनिर्विण्णो नहङ्कारी तं लक्ष्मीर्भजते नरं न तेषामापदः सन्ति नाधयो व्याधयस्तथा ये तवानन्यमनसः कुर्वन्त्यर्चनवन्दनां सर्वरोगैर्विरहिताः सर्वपापविवर्जिताः त्वदभावभक्त्याः सुखिनो भवन्ति चिरजीविनः त्वं ममापन्नकामस्य सर्वातिथ्यं चिकीर्षतः अन्नमन्नपते दातुम् अभितः श्रद्धयार्हसि ये च तेऽनुचराः सर्वे पादोपान्तं समाश्रिताः माठरारुणदण्डाद्यास्तांस्तान् वन्दे सनिक्षुभान् शुभया सहिता मैत्री याश्चान्या भूतमातरः ताश्च सर्वा नमस्यामि पातुं मां शरणागताम् श्रीसूर्यदेवार्पणमस्तु त्वं भानो जगतश्चक्षुस्त्वमात्मा सर्वदेहिनां त्वं योनिः सर्वभूतानां त्वमाचारः क्रियावतां त्वं गतिः सर्वसाङ्ख्यानां योगिनां त्वं परायणाम् अनावृत्तार्गलद्वारं त्वं गतिस्त्वं मुमुक्षतां त्वया सन्धार्यते लोकस्त्वया लोकः प्रकाश्यते त्वया पवित्रीक्रियते निर्व्याजं पाल्यते त्वया त्वामुपस्थाय काले तु ब्रह्मणा वेदपारगाः स्वशाखा विहितैर्मन्त्रैः अर्चन्त्य ऋषिगणार्चितां तव दिव्यं रथं यान्ताम् अनुयान्ति वरार्थिनः सिद्धचारणगन्धर्वा यक्षगुह्यकपन्नगाः त्रयस्त्रिंशच्च वै देवास्तथा वैमानिका गणाः सोपेन्द्राः समहेन्द्राश्च त्वामिष्ट्वा सिद्धिमागताः उपयान्त्यर्चयित्वा तु त्वां वै प्राप्तमनोरथाः दिव्यमन्दारमालाभिस्तूर्णं विद्याधरोत्तमाः गुह्याः पितृगणाः सप्त ये दिव्या ये च मानुषाः ते पूजयित्वा त्वामेव गच्छन्त्यासु प्रधानतां वसवो मरुतो रुद्रा ये च साध्या मरीचिपाः वाल्खिल्यादयः सिद्धाः श्रेष्ठत्वं प्राणिनां गताः सब्रह्मकेषु लोकेषु सप्तष्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते सन्ति चान्यानि सत्त्वानि वीर्यवन्ति महान्ति च न तु तेषां तथा दीप्तिः प्रभावो वा यथा तव
ज्योतिंसि त्वयि सर्वाणि त्वं सर्वज्योतिषां पतिः त्वयि सत्यं च सत्त्वं च सर्वे भावाश्च सात्विकाः त्वत्तेजसा कृतं चक्रं सुनाभं विश्वकर्मणा देवारीणां मदो येन नासितः सारङ्गधन्वना त्वमादायांशुभिस्तेजो निदाघे सर्वदेहिनां सर्वौषधीरसानां च पुनर्वर्षासु मुञ्चसि तपन्त्यन्ये दहन्त्यन्ये गर्जन्त्यन्ये तथा घनाः विद्योतन्ते प्रवर्षन्ति तव प्रावृषिरश्मयः न तथा सुखयत्यग्निर्न प्रावारा न कम्बलाः शीतवार्तादितं लोकं यथा तव मरीचयः त्रयोदशद्वीपवतीं गोभिर्भासयसे महीं त्रयाणामपि लोकानां हितायैकः प्रवर्तसे तव यद्युदयो न स्यात् अन्धं जगदिदं भवेत् न च धर्मार्थकामेषु प्रवर्तेरन्मनीषिणः आधानपशुबन्धेष्टि मन्त्रयज्ञतपः क्रियाः त्वत्प्रसादादवाप्यन्ते ब्रह्मक्षत्रविशां गणैः यदहरब्रह्मणः प्रोक्तं सहस्रयुगसंहितां तस्य त्वमादिरन्तश्च कालज्ञैः परिकीर्तितः मनूनां मनुपुत्राणां जगतो मानवस्य च मन्वन्तराणां सर्वेषाम् ईश्वराणां त्वमीश्वरः संहारकाले सम्प्राप्ते तव क्रोधविनिःसृतः संवर्तकाग्निस्त्रैलोक्यं भस्मीकृत्यावतिष्ठते त्वदधीधिति समुत्पन्ना नानावर्णा महाघनाः सैरावताः शासनयः कुर्वन्त्या भूत्सम्प्लवां कृत्वा द्वादशधात्मानं द्वादशादित्यतां गतः संहृत्यैकार्णवं सर्वं त्वं शोषयसि रश्मिभिः त्वामिन्द्रमाहुस्त्वं रुद्रस्त्वं विष्णुस्त्वं प्रजापतिः त्वमग्निस्त्वं मनः सूक्ष्मं प्रभुस्त्वं ब्रह्म शाश्वतं त्वं हंसः सविता भानुः अंशुमाली वृषा कपिः विवस्वान्मिहिरः पूषा मित्रो धर्मस्तथैव च सहस्ररश्मिरादित्यस्तपनस्त्वं गवां पतिः मार्तण्डोर्कोरविः सूर्यः शरण्यो दिनकृत्तथा दिवाकरः सप्तसप्तिर्धामकेशी विरोचनः आशुगामी तमोघ्नश्च हरिताश्वच्च कीर्त्यसे सप्तम्यामथवा षष्ठ्यां भक्त्या पूजां करोति यः अनिर्विण्णो नहङ्कारी तं लक्ष्मीर्भजते नरं न तेषामापदः सन्ति नाधयो व्याधयस्तथा ये तवानन्यमनसः कुर्वन्त्यर्चनवन्दनां सर्वरोगैर्विरहिताः सर्वपापविवर्जिताः त्वद्भावभक्त्याः सुखिनो भवन्ति चिरजीविनः त्वं ममापन्नकामस्य
सर्वातिथ्यं चिकीर्षतः अन्नमन्नपते दातुम् अभितः श्रद्धयार्हसि ये च तेऽनुचराः सर्वे पादोपान्तं समाश्रिताः माठरारुणदण्डाद्यास्तांस्तान् वन्दे सनिक्षुभान् शुभया सहिता मैत्री याश्चान्या भूतमातरः ताश्च सर्वा नमस्यामि पातुं मां शरणागताम् श्रीसूर्यदेवार्पणमस्तु त्वं भानो जगतश्चक्षुस्त्वमात्मा सर्वदेहिनां त्वं योनिः सर्वभूतानां त्वमाचारः क्रियावतां त्वं गतिः सर्वसाङ्ख्यानां योगिनां त्वं परायणाम् अनावृत्तार्गलद्वारं त्वं गतिस्त्वं मुमुक्षताम् त्वया सन्धार्यते लोकस्त्वया लोकः प्रकाश्यते त्वया पवित्रीक्रियते निर्व्याजं पाल्यते त्वया त्वामुपस्थाय काले तु ब्रह्मणा वेदपारगाः स्वशाखा विहितैर्मन्त्रैः अर्चन्त्य ऋषिगणार्चिताम् तव दिव्यं रथं यान्ताम् अनुयान्ति वरार्थिनः सिद्धचारण गन्धर्वा यक्षगुह्यकपन्नगाः त्रयस्त्रिंशच्च वै देवास्तथा वैमानिका गणाः सोपेन्द्राः समहेन्द्राश्च त्वामिष्ट्वा सिद्धिमागताः उपयान्त्यर्चयित्वा तु त्वां वै प्राप्तमनोरथाः दिव्यमन्दारमालाभिस्तूर्णं विद्याधरोत्तमाः गुह्याः पितृगणाः सप्त ये दिव्या ये च मानुषाः ते पूजयित्वा त्वामेव गच्छन्त्यासु प्रधानताम् वसवो मरुतो रुद्रा ये च साध्या मरीचिपाः वाल्खिल्यादयः सिद्धाः श्रेष्ठत्वं प्राणिनां गताः सब्रह्मकेषु लोकेषु सप्तष्वप्यखिलेषु च न तद्भूतमहं मन्ये यदर्कादतिरिच्यते सन्ति चान्यानि सत्त्वानि वीर्यवन्ति महान्ति च न तु तेषां तथा दीप्तिः प्रभावो वा यथा तव ज्योतिंषि त्वयि सर्वाणि त्वं सर्वज्योतिषां पतिः त्वयि सत्यं च सत्त्वं च सर्वे भावाश्च सात्विकाः त्वत्तेजसा कृतं चक्रं सुनाभं विश्वकर्मणा देवारीणां मदो येन नासितः सारङ्गधन्वना त्वमादायान्शुभिस्तेजो निदाघे सर्वदेहिनां सर्वौषधीरसानां च पुनर्वर्षासु मुञ्चसि तपन्त्यन्ये दहन्त्यन्ये गर्जन्त्यन्ये तथा घनाः विद्योतन्ते प्रवर्षन्ति तव प्रावृषिरश्मयः न तथा सुखयत्यग्निर्न प्रावारा न कम्बलाः शीतवार्तादितं लोकं यथा तव मरीचयः त्रयोदशद्वीपवतीं गोभिर्भासयसे महीं त्रयाणामपि लोकानां
हितायैकः प्रवर्तसे तव यद्युदयो न स्यात् अन्धं जगदिदं भवेत् न च धर्मार्थकामेषु प्रवर्तेरन्मनीषिणः आधानपशुबन्धेष्टि मन्त्रयज्ञतपः क्रियाः त्वत्प्रसादादवाप्यन्ते ब्रह्मक्षत्रविशां गणैः यदहरब्रह्मणः प्रोक्तं सहस्रयुगसंहितां तस्य त्वमादिरन्तश्च कालज्ञैः परिकीर्तितः मनूनां मनुपुत्राणां जगतो मानवस्य च मन्वन्तराणां सर्वेषाम् ईश्वराणां त्वमीश्वरः संहारकाले सम्प्राप्ते तव क्रोधविनिःसृतः संवर्तकाग्निस्त्रैलोक्यं भस्मीकृत्यावतिष्ठते त्वदधीधिति समुत्पन्ना नानावर्णा महाघनाः सैरावताः शासनयः कुर्वन्त्याभूत्सम्प्लवम् कृत्वा द्वादशधात्मानं द्वादशादित्यतां गतः संहृत्यैकार्णवं सर्वं त्वं शोषयसि रश्मिभिः त्वामिन्द्रमाहुस्त्वं रुद्रस्त्वं विष्णुस्त्वं प्रजापतिः त्वमग्निस्त्वं मनः सूक्ष्मं प्रभुस्त्वं ब्रह्म शाश्वतं त्वं हंसः सविता भानुः अंशुमाली वृषा कपिः विवस्वान्मिहिरः पूषा मित्रो धर्मस्तथैव च सहस्ररश्मिरादित्यस्तपनस्त्वं गवां पतिः मार्तण्डोर्कोरविः सूर्यः शरण्यो दिनकृत्तथा दिवाकरः सप्तसप्तिर्धामकेशी विरोचनः आशुगामी तमोघ्नश्च हरिताश्वच्च कीर्त्यसे सप्तम्यामथवा षष्ठ्यां भक्त्या पूजां करोति यः अनिर्विण्णो नहङ्कारी तं लक्ष्मीर्भजते नरं न तेषामापदः सन्ति नाधयो व्याधयस्तथा ये तवानन्यमनसः कुर्वन्त्यर्चनवन्दनां सर्वरोगैर्विरहिताः सर्वपापविवर्जिताः त्वद्भावभक्त्याः सुखिनो भवन्ति चिरजीविनः त्वं ममापन्नकामस्य सर्वातिथ्यं चिकीर्षतः अन्नमन्नपते दातुम् अभितः श्रद्धयार्हसि ये च तेऽनुचराः सर्वे पादोपान्तं समाश्रिताः माठरारुणदण्डाद्यास्तांस्तान् वन्दे सनिक्षुभान् शुभया सहिता मैत्री याश्चान्या भूतमातरः ताश्च सर्वा नमस्यामि पातुं मां शरणागताम् श्रीसूर्यदेवार्पणमस्तु।